बालिकलज्जल प्रवाह पावितस्तरे कलेवलम्ब्य लम्बिताम्बुजङ्गमालिकां डमड्डमड्डमन्निनादमड्डमर्वयुच्चकार चण्डताण्डवं तनोतु नः शिव शिवम् जटाकटाह सम्भ्रमभ्रमन्निलिम्पनर्जरी विलोलवीचि वल्लरी विराजमानमूर्धनादगद्गद्गज्ज्वलल्ललाटभट्टपावते किशोरचन्द्रशेखरे रति प्रदक्षिणं मम सदाशिवं भजाम्यहं सदाशिवं भजाम्यहम् नमः शिवाय सहस्रलोचन प्रवृत्य शेषलेख शङ्कर प्रसूलधूलितोरणि विदुसराङ्घ्रिभुजङ्गराजमालया निबद्धजाटचूटक श्रियैचिराय जालतां चकोरबन्धुशेखर धनञ्जयस्फुलिङ्गपालिनीतपञ्चसायकं नमन्निलिम्बनायकं सुधामयूखलेखया विराजमान शिखरं महाकपालि सम्पदे शिरोजटारणास्तु अखर्व सर्वमङ्गला कलाकदम्बमञ्जरी ब्रह्मणामधुव्रतं स्मरान्तकं पुरान्तकं भवान्तकं। જોરદાર તાળીઓથી આ દીકરીઓની કૃતિઓને વધાવી આપણે ખરેખર થોડી વાર તો એવું લાગ્યું કે ખુદ મહાદેવ આવી અને તાંડવ નૃત્ય કરતા હોય એવો આપણને આભાસ થયો. જોરદાર તાળી.